अथ रुद्रयामळयोक्त श्रीशिवसहस्रनामस्तोत्रम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। अस्य श्रीशिवसहस्रनामस्तोत्रमहामन्त्रस्य शम्भुर्ऋषिः अनुष्टुप्छन्दः सदाशिवो देवता महेश्वर इति बीजम् गौरीशक्तिः सर्वैरिति कीलकम् श्रीसाम्ब सदाशिवप्रीत्यर्थे जपे विनियोगः। ध्यानम् शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रम् शूलं वज्रं च खड्गं परशुमभयदं दक्षिणाङ्गे वहन्तम् नागं पाशं च घण्टां वरडमरुयुतं चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। ॐ हिरण्यबाहुः सेनानीर्दिक्पतिस्तरुराडुरः हरिकेशः पशुपतिर्महान् सस्पिञ्जरो मृडः दिव्याधिर्बभ्रुषः श्रेष्ठः परमात्मा सनातनः सर्वान्नराज्जगत्कर्ता पुष्टीशो नन्दिकेश्वरः आतताये महारुद्रः संसारास्त्रसुरेश्वरः उपवीतिरहन्तात्मा क्षेत्रेशो वननायकः रोहितस्थपतिः सूतो वाणिजो मन्त्रिरुन्नतः क्षेत्रेशो हुतभुग्देवो भुवन्तिर्वारिवस्कृतः उच्चैर्घोषो घोररूपः पत्तीशः पाशमोचकः ओषधीशः पञ्चवक्त्रः कृत्स्नवीतो भयो नघः सहमानः स्वर्णरेता निर्व्याधिर्निरुपप्लवः आव्याधिनीशः ककुभो निषङ्गीस्तेन रक्षकः मन्त्रात्मा तस्कराध्यक्षो वञ्चकः परिवञ्चकः अरण्येशः परिचरो निचेरुस्तायुरक्षकः प्रकृतीशो गिरिचरः कुलुञ्चेशो गुहेष्टदः भवः शर्वो नीलकण्ठः कपर्दी त्रिपुरान्तकः युक्तकेशो गिरिशयः सहस्राक्षः सहस्रपात् शिपिविष्टश्चन्द्रमौळिर्ह्रस्वो मीडुष्टमो नघः वामनो व्यापकः शूली वर्षीयानजडो ननुः ऊर्म्यः सूर्म्योऽग्र्यः शीभ्यः प्रथमः पावकाकृतिः आचारस्तारकस्तारो वस्वन्योऽनन्तविग्रहः द्विष्यस्रोतस्य ईशानो धुर्यो गव्यो मनोन्मनः पूर्वजो परजो ज्येष्ठः कनिष्ठो विश्वलोचनः अप्रगल्भ्यो मध्यमोर्म्यो जघन्यो बुद्ध्रियः शुभः प्रतिसूर्योऽनन्तरूपः सौम्यो याम्यः सुराश्रयः
खल्यो वर्यो भयक्षेभ्यः श्लोक्यः पथ्यो नभोऽग्रणीः वन्यो वसान्यः पूतात्मा श्रवः कक्ष्यः प्रतिश्रवः आशुषेनो महासेनो महावीरो महारथः शूरोऽतिघातको वर्मी वरूथी बिल्मिरुद्यतः श्रुतसेनः श्रुतः साक्षी कवची वशकृद्वशी अहनन्योऽनन्यनाथो दुन्दुभ्योरिष्टनाशकः धृष्णुः प्रमृश ईज्यात्मा वदान्यो वेदसम्मतः तीक्ष्णेषु पाणिः प्रहितः स्वायुधः शस्त्रवित्तमः सुधन्वा सुप्रसन्नात्मा विश्ववक्त्रः सदा गतिः श्रुत्युः पथ्यो विश्वबाहुः काट्यो नीप्यः शुचिस्मितः सूद्यः सरस्यो वैशन्तो नाद्यः कूप्यऋषिर्मुनिः वट्यो वर्ष्यो वर्णरूपः कुमारः कुशलोऽतुलः मेध्यो वेद्यो मेघशक्तिर्विद्युत्यो मेघविक्रमः दुराधरो दुराराध्यो निर्द्वन्द्वो दुःसहप्रदः ईध्रियः क्रोधशमनो जातूकर्ण्यः पुरुष्टुतः आतप्यो वायुरजरो वात्यः कात्यायनी प्रियः वास्तव्यो वास्तुपो रेष्म्यो विश्वमूर्धा वसुप्रदः सोमस्ताम्रोरुणः शङ्गो रुद्रः सुखकरः सुहृत् उग्रो भीमो भीमकर्मा भीमो भीमपराक्रमः अग्रे वधो हनेयात्मा हन्ता दूरवधो वधः शम्भुर्मयो भोर्नित्यश्च शङ्करः कीर्तिसागरः मयस्करः शिवतरः खण्डः परशुजः शुचिः तीर्थ्यः कूल्यो मृताधीशः पार्यो वार्यो मृताकरः शुद्धः प्रतरणो मुख्यः शुद्धपाणिरलोलुपः उच्चमुत्तरणस्तार्यस्तार्यज्ञस्तार्यहृद्गतिः आतार्यः सारभूतात्मा सारग्राही दुरत्ययः आलाद्यो मोक्षदः पथ्योऽनर्थः सत्यसङ्गरः षष्ट्यः फेन्यः प्रवाह्यश्च सिकत्यः सैकताश्रयः इरिण्योऽग्रामणीः पुण्यः शरण्यः शुद्धशासनः वरेण्यो यज्ञपुरुषो यज्ञेशो यज्ञनायकः।